श्रीमद्भागवतमहापुराणं चतुर्थस्कन्धः अथ एकादशोऽध्यायः। நான்காவது ஸ்கந்தம் 11வது அத்தியாயம். ஸ்வயம்புவ மனு துருவனிடம் போரை நிறுத்த கூறல். மைத்ரேய உவாச்ச நிஷம்ய கததாமேவம் ரிஷீணாம் தனுஷி த்ருவः சந்ததேஸ்திரம் உபஸ்பிருஷ்ய யன்னாராயணநிர்மிதம் சந்தீயமான ஏதஸ்மின் மாயா குஹ்யகநிர்மிதாः क्षिप्रं विनेशुर्विदुरक्लेशा ज्ञानोदये यथा तस्याशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्काः कलहंसवाससः विनिसृता आविभिषुर्विशद्बलं यथा वनं भीमरवाशिखण्डिनः तैस्तिग्मधारैः प्रदनेशिलीमुखैर्हितस्ततः पुण्यजना उपद्रुताः तम् अभ्यधावन् कुपिता उदायुधाः सुपर्णमुन्नद्धपनायिवाहयः सतान् पृषत्कैरभिधावतो मृधे निकृत्तबाहुरुशिरोधरोदरान् निनाय लोकं परमर्कमण्डलं व्रजन्ति निर्भित्य यमोध्वरेतसः तान् हन्यमानान् अभिवीक्ष्य गुह्यकान् अनागसश्चित्ररथेन भूरिशः औतानपादिं कृपया पितामहो मनुर्जगादोपगतः सहर्षिभिः मनुरुवाच अलं वत्सातिरोषेण तमोद्वारेण पाप्मना येन पुण्यजनानेतानवधिस्त्वमनागसः नास्मत्कुलोचितं तात कर्मैतत्सद्विगर्हितं वधो यदुपदेवानामारब्धस्ते कृतैनसाम् नन्वे कस्यापराधेन प्रसङ्गात् बहवो हताः भ्रातुर्वधाभितप्तेन त्वयाङ्गभ्रातृवत्सलः नायं मार्गो हि साधूनां ऋषिकेशानुवर्तिनां यदात्मानं परागृह्य पशुवद्भूतवैशसं सर्वभूतात्मभावेन भूतावासं हरिं भवान् आराध्यापदुराराध्यं विष्णोस्तत्परमं पदम् सत्वं हरेरनुद्यातस्तत्पुंसामपि सम्मतः कथं त्ववद्यं कृतवान् अनुशिक्षन् सतां व्रतम् तितिक्षया करुणया मैत्र्या चाखिल जन्तुषु समत्वेन च सर्वात्मा भगवान् सम्प्रसीदति सम्प्रसन्ने भगवति पुरुषः प्राकृतैर्गुणैः विमुक्तो जीवनिर्मुक्तो ब्रह्मनिर्वाणमृच्छति भूतैः पञ्चभिरारब्धैर्योषित्पुरुष एव हि तयोर्व्यवायात् सम्भूतिर्योषित्पुरुषयोरिह एवं प्रवर्तते सर्गः स्थितिः संयम एव च गुणव्यतिकरात् राजन्मायया परमात्मनः निमित्रमात्रं तत्रासीद् निर्गुणः पुरुषर्षभः व्यक्ताव्यक्तमिदं विश्वं यत्र भ्रमति लोहवत् सकल्विदं भगवान् कालशक्त्या गुणप्रवाहेन विभक्तवीर्यः करोत्यकर्तैव निहन्त्य हन्ता चेष्टा विभोम्नः खलु दुर्विभाव्या सोऽनन्दोऽन्तकरः कालो अनादिरादिकृदव्ययः जनं जनेन जनयन् मारयन् मृत्युनान्तकम्
न वै स्वपक्षोऽस्य विपक्ष एव वा परस्य मृत्योर्विशतः समं प्रजाः तं दावमानं ननुदावन्त्यनीशा यथा रजांस्यनिलं भूतसङ्घाः आयुषोपचयं जन्तोस्तथैवोपचयं विपुः उपाभ्यां रहितस्वस्थो दुःस्थस्य विदधात्यसौ केचित् कर्म वदन्त्येनं स्वभावमपरे नृप एके कालं परे दैवं पुंसः काममुतापरे अव्यक्तस्याप्रमेयस्य नानाशक्त्युदयस्य च न वै चिकीर्षितं तात को वेदात स्वसम्भवं न चैते पुत्रकभ्रातुर्हन्तारो धनदानुगाः विसर्गादानयोस्तात पुंसो दैवं हि कारणम् स एव विश्वं सृजति स एवावतिहन्ति च अतापि ह्यनहङ्कारान्नाज्यते गुणकर्मभिः एष भूतानि भूतात्मा भूतेशो भूतभावनः स्वशक्त्या मायया युक्तः सृजत्यत्ति च पाति च तमेव मृत्युम् अमृतं तात दैवं सर्वात्मनोपेहि जगत्परायणं यस्मै बलिं विश्वसृजो हरन्ति गावो यथा वैनसि दामयन्त्रिताः यः पञ्चवर्षो जननीं त्वं विहाय मातुः सपत्न्या वचसा भिन्नमर्मा वनं गतस्तपसा प्रत्यगक्षम् आराध्य लेभे मूर्ध्निपदं त्रिलोक्याः तमेनमङ्गात्मनि मुक्तविग्रहे व्यपाश्रितं निर्गुणमेकमक्षरम् आत्मानमन्विच्य विमुक्तमात्मदृक् यस्मिन्निदम्भेतम् असत्प्रतीयते त्वं प्रत्यगात्मनि तदा भगवत्यनन्द आनन्दमात्र उपपन्न समस्तशक्तौ भक्तिं विदाय परमां शनकैरविद्या ग्रन्थिं विभेत्स्यसि ममाहमिति प्ररूढं सम्यच्चरोषं भद्रं ते प्रतीपं श्रेयसां परं श्रुतेन भूयसा राजन्नगदेन यथामयम् येनोपसृष्टात् पुरुषाल्लोक उद्विजते भृशं न बुधस्तद्वशं गच्छेत् इच्छन्न भयमात्मनः हेलनं गिरिशभ्रातुर्दनदस्य त्वया कृतम् यज्जग्निवान् पुण्यजनान् भ्रातृघ्नानित्यमर्षितः तं प्रसादाय वत्साशु सन्नत्या प्रश्रयोक्तिभिः न यावन्महतां तेजः कुलं नोऽभिभविष्यति एवं स्वायम्भुवः पौत्रं अनुशास्य मनुर्ध्रुवं तेनाभिवन्दितः साकं ऋषिभिः स्वपुरं ययौ इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे एकादशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।